श्री वेदपुरुषाय नमः। अथ तृतीयोऽध्यायः। हरिः ॐ। समिधाग्निं ध्रुवशतघृतिरबोधयता तिथिम् अस्मिन् अभ्याजुहोतन शुचविद्धाय शोतिखे घृतं तीव्रं जुहोतन अग्नये जातवेदसे तन्त्वाशमेभिरङ्गिर घृतेन वर्धयामसि बृहत्सोताज्यादिश्च उपक्वाग्ने हविष्मतिरघृतातिर जन्तु अभ्यता दुःखश्वसमिधो मम भूर्भुवः स्वर्गोरिव भूम्ना पृथिवीवा परिम्ना तस्यास्ते पृथिवी देवायजानि पृथेऽग्निमन्ना दमन्ना ध्यायादधे अयङ्गो प्रश्निरक्रामीदशदन् नातरं पुरः इतरं च प्रायन्त स्वाहा अन्तःसरतिरोचनाच प्राणादपानते व्यक्षन्महिषो देवं ऋग्गुं श्रद्धामभिराजति भक्तङ्गाय धीयते प्रतिवस्तरद्युभिः अन्तःसरतिरोचनाच प्राणादपानते व्यक्षन्महिषो देवं ऋग्गुं श्रद्धामभिराजति भक्तङ्गाय धीयते प्रतिवस्तरद्युभिः अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्भर्तो ज्योतिर्भर्तः स्वाहा सूर्यो भर्तो ज्योतिर्भर्तः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा सजरधेन सवित्रा सजोरात्रिन्द्रभक्त्या जुघानो अग्निर्देतु स्वाहा सजोर देवेन सवित्रा सजोरुघसेन्द्रभक्त्या जुघानः सूर्योऽभ्येतु स्वाहा उपप्रयन्तो अध्वरम् मन्त्रं भूते माग्नये आरे अस्मि च धृण्मते अग्निर्मूर्धा दिवः ककुत्पतेः पृथिव्या अयम् अपागुरेतागुषिजिन्वते उभावामिन्द्राग्ने आहुबभ्या उभारादशः सहमादयद्धि उभादाकाराभिषागुं रयेनामुभाभाजस्य सातये हुये राम अयं तेजो निर्थियो जातो अरोचथाः तं जानन्नग्न आरोहथान वर्धयारयन् अयमिह प्रथमो धातृ वीरेहोता जयेशो अध्वरे क्वीड्यः यमप्रभानो भृगवो भिरुरुचिर्बाणे सुचित्रं विभ्वं विषे विषे वस्य प्रज्ञामानो द्युतग्ं शुक्रं दुधुरे अरायाः पायाः सहस्रशा वृषिं तानोपा अग्ने शीतन्वं पाय युर्धा अग्ने चायर्मे देहि भर्तोदा अग्ने भर्तो मे देहि अग्ने जन्मे तन्वा ओनम्
तन्म अप्रेण इंदाना स्वाशतग्गं हेमाद्युमन्तगं समिधीमहि वयस्वन्तो वयस्कृतगं सहस्वन्तः सहस्कृतम् अग्ने सपत्नदं वनमदब्दास अदाभ्यम् चित्रावसो स्वतेते च पारमसेय सन्त्वमग्ने सूर्यस्य वर्चसा गताः सम्रेखेण गुश्रुतेन सम्प्रियेण दाना समहमायोगासं वर्चसासं प्रजया सगुराय स्पोखेन निगेया अन्धस्तान्धो भक्षेय महस्तमहो भो भक्षेयोर यशोर्जम्बो भक्षेयराय स्पोखस हराय स्पोखं भो भक्षेय रेवकीरमध्व मस्मिन् यो नावस्मिन् गोष्ठेऽस्मिन् लोकेऽस्मिन् च एवस्त नापगाता सद्गुं एकासि विश्वरोप्यरजामा विषगो पत्तेन उपत्वाग्ने दिवे दिवे दोषावस्तरधिया भयम् नमो भरन्त एम श्रीराजन्त मध्वराणां गोपामृतस्य देवीं वर्धमानगुं स्वेदमे सनः पिते वासो न वेग्नेषु पायनो भव सतस्वानः स्वस्ताये अग्ने त्वन्नो अन्तम उत्तत्रातः शिवो भवा वरोऽस्यः वसुरग्निर्वसुस्रवा अस्थानक्षे जमत्तमग्रायुन्दातं पाशोतिष्ठति दिवः सुम्नाय नो नमीमहे सखिभ्यः नो बोधिधृधि हवमृख्यानो अगायतः समस्मातः इद एयदित एहि काम्या एत मयिवः कामधरणं भूयात सोमाननुसरणं कृणोहि ब्रह्मणस्पते कक्षेवं तं योषिजः जोरेवान्यो अमीवः वसुभित्पुष्टिवर्धनः सनः शिखक्तुजस्तुरः मानः सगुंसो अररुखो धूर्तिः प्रणङ्मत्यस्य रक्षाणो ब्रह्मणस्पते महेत्रेण मवोस्तु दुःखं वित्रचार्जं नः दुराधरेखं वरुणस्य न हि ते मम तननाध्वशुभार लेखो ईशेरि पुरधसद्दूषः ते हि पुत्रासो अदितेः प्रजेवसे मर्त्याय ज्योतिर्जक्षं तजस्रं कदातनस तरेरशिनेन्द्रशस्तसि दासुखे उपोपिन्नु मघवन् भूय इन्नुते दानं देवस्य पृच्छते ततः सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयातः परिते दूधभोरथोऽस्मात् अश्नोते विश्वतः येन रक्षसि दासुखाः भूर्भुवः स्वः सुप्रजाः प्रजाभिः स्यादुश्रुभिरोभिरैः सुपोघाः पोघैः नभ्य प्रजा मे पाहि सदृश पशुं मे पाय सर्जपितं मे पाहि
आगन्मा विश्ववेदस मस्मभ्यं वसोभित्तामम् अग्ने सम्राजभिर्जन्मभिषः आयच्छस्व अयमग्निरगृहपतिरगारयपत्याः प्रजाया वसोभित्तमः अग्ने गृहपते विद्युम् नमभिषः आयच्छस्व अयमग्निः पुरीक्षोरयेमान् पुष्टिवर्धनः अग्ने पुरीक्षाभिद्युम् नमभिषः आयच्छस्व गृहामभिभीत मामे पद्ममूर्जं बिभ्रत एमसि ऊर्जं बिभ्रद्वः सुमनाः सुमेधा गृहाणि विमनसामोदमानः जेघामभ्येति प्रवसन्ये कुशो मनसो बहोः गृहानुपवया महेतेनो जानन्तु जानतः उपहूता इह गाव उपहूता अजावयः अथो अन्नस्य कीलाल उपहूतो गृहे गुणः सेनायवः शान्ति प्रपदे शिवगु सग्मगु संयोः संयोः प्रगासिन हवामहे मरुतसरिषा दशः करम्भेन सदोघसः यद्ग्रामे यदरण्ये यतस भायां यदिन्द्रिये यदेन सक्रेम भय निदं तदवयजामहे स्वाहा गोघो न इन्द्रात्र प्रत्यशो देरस्तेक्ष्मते सुक्ष्मिन्नवयाः महचिद्यस निदुघो जभ्यादिक्ष्मतो मरुतो बन्धते गीः अक्रं कर्म कर्म कृतः सह बातामयो भुवा देवेभ्यः कर्म कृत्वा सम्प्रेतः शता भुवः अभावृथा निचं पुनः निचेरुरति निचं पुनः अवदेवरदेव कृतमेनो जासिख मरमर्तेरमर्त्य कृतं पुरुरावणो देवरिषस्पाहि पूर्णा दर्भि परापत पूर्ण पुनरापत भस्मेव विक्रीणा वः एघमूर्जगु शतक्रत देहि मे ददामि ते निमे देहि निते दधे निहारं परासि मे निहारं निहाराणि ते स्वाहा अक्षन्नमे मदं तयव प्रिया अधोघत असोघत स्वभावनो विप्राण विष्ठय मतेजो जामिन्द्रते हरिषु सम्प्रेषन्त्वा भयं भगवन्नं विहेमहि प्रणोनं पूर्णबन्धुरस्तोतो जाशिवशाम् अनु जोजानिन्द्रते हरि सुसम्प्रेषन्त्वा भयं भगवन्नं विहेमहि प्रणोनं पूर्णबन्धुरस्तोतो जाशिवशाम् अनु जोजानिन्द्रते हरि मनोन्वामहेनारा सगुंसेन सोमेन पित्रेण समन्मभिः आन एको मनः पुनः वृत्वे दक्षाय जीवसि जोक्षसूर्यं दृशे पुनर्नः पितरो मनो ददातु दैव्यो जनः
जेदम्रातगुंसते महि भयदूषमभ्रते तव मनसनो बिभ्रतः प्रजावन्तः शते महि एकते रुद्रभागः सहस्वद्राम्बिकया त्वं जुघस्व स्वाहैकते रुद्रभाग आकुष्टे पशो अवरुद्रमधीमयवदेवं त्र्यम्बकं यथा नो वच संस्कारभ्यथानः श्रेयसंस्कारभ्यथान व्यवसाययात् मेघजमसि मेघजङ्गमेश्वाय पुरुखाय मेघजम् सुखं मेघाय मे क्षेत्रम्बकं ददामहे सुगन्धिं पुष्टिवर्धनं न उर्वारुकमिव बन्धनामृतरमुक्षेयमामृतात् त्र्यम्बकं ददामहे सुगन्धिं पतिवेदनं न उर्वारुकमिव बन्धनादितो मुक्षेयमामृतः एतत्ते रुद्रावसन्तेन परो मूजवतोति अवततधन्वापि नाकावचः कृत्तिवासा अहिगुंसन्नः शिवोति त्रयगं जमदग्नेः कश्यपश्य त्रयोघं यद्देवेहोत्रयोघं तन्नो अस्तु त्रयोघं शिवो नाम शिष्यदितिष्ठे पिता नमस्ते अस्तु नाम गुंसीः निवर्तयाम्यायोगेनाध्याय प्रजननाय हराय स्पोखाय सुप्रजास्वाय शिवीर्जाय इति श्रीभाष्ये संहितायां तृतीयोऽध्यायः।